श्रीकान्तिमतीश्वरी अष्टकं श्रीः श्रीमद्वेणुवरेश्वरस्य रमणीं सीताशुपिम्बबाणनां सिञ्जुन्नूपुरकोमलाङ्कितकमलां केयूरहारान्वितां रत्नस्यूतकिरीटकुण्डलधरां हेलाविनोदप्रियां श्रीमत्कान्तिमतीश्वरीं यदि भजे श्रीराजराजेश्वरीं तत्त्वज्ञानिहृदं जमद्यनिलयां ताम्रापगातीरगां कारुण्याम्बुनिधं तडितुलितभां तालीतलश्यामलां लीलासृष्टिविदायिनीं तनुभृतां तत्पर्यबोधाप्तये तन्वीं कान्तिमतीश्वरीं यदि भजे श्रीराजराजेश्वरीं सङ्गीतामृतसिन्धुमध्यभवनां साहित्यनित्यादरां स्वारस्याद्भूतनाथ वीक्षणपरां सालोक्यमुख्यादिदां साधुभ्यः सकलामरार्तिमहासाम्राज्यलक्ष्मीप्रदां सान्त्वीं कान्तिमतीश्वरीं यदि भजे श्रीराजराजेश्वरीं कल्याणीम् अखिलाण्डकोटिजननीं कल्हारदामोज्ज्वलां कस्तूरीतिलकाभिरामनिटिलां कञ्चासनाराधितां कामारे कनकाचलेन्द्रधनुषः कारुण्यवारान्निधेः कान्तां कान्तिमतीश्वरीं यदि भजे श्रीराजराजेश्वरीं भक्तानां भयजालभञ्जनकरीं भान्वब्ज शुक्रेक्षणां भाग्योद्धारगुणान्वितां भगवतीं भण्डासुरध्वंसिनीं भास्वदन्त्रकिरीटकुण्डलधरां भद्रासनाध्यासिनीं भव्यां कान्तिमतीश्वरीं यदि भजे श्रीराजराजेश्वरीं देवानामभयप्रदां विधिनुतां दृष्टापहन्तीं सुखां देशानेकादिगन्तमभ्यनिलयां देहार्धदास्याप्रियां माधुर्याकरचन्द्रकण्डमकुटां देवाङ्गनासेवितां देवीं कान्तिमतीश्वरीं यदि भजे श्रीराजराजेश्वरीं दुष्टाटोपविनाशनैकनिपुणां दौर्भाग्यविच्छेदिनीं दुर्मात्सर्यमदाभिमानमथिनीं दुःखापहां प्राणिनां दुर्वारामितदैत्यभञ्जनकरीं दुःस्वप्नहन्तीं शिवां दुर्गां कान्तिमतीश्वरीं यदि भजे श्रीराजराजेश्वरीं मन्दस्मेरमुखाम्बुजां मरकतश्यामां महावैभवां मातङ्गी महिषासुरस्य शमनीं माताङ्गकुम्भस्थिनीं मन्दारद्रुमसन्निभां सुमधुरां सिंहासनाध्यासितां मान्यां कान्तिमतीश्वरीं यदि भजे श्रीराजराजेश्वरीं इति शृङ्गेरी श्रीजगद्गुरु श्री सच्चिदानन्द शिवाभिनवनृसिंह भारती स्वामिभिः विरचितं श्रीकान्तिमतीश्वरी अष्टकं सम्पूर्णम्।